नमस्ते प्रिय प्रेक्षकाः। अतः श्रीमद मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् प्रचेतसां कथाः इति एकोनविंशतितम दशकात् समुद्धृतः अन्तिमः श्लोकः दशमः श्लोकः अहमत्र पठामि। अवाप्य दक्षं च सुदं कृताध्वराः प्रचेतसो नारदलब्धया गिरा अवापुरानन्दपदं तदाविधः त्वमीश वादालयनाथ पाहि माम्। अतः श्लोकस्य पदच्छेदः अवाप्य दक्षं च सुदं कृताध्वराः प्रचेतसः नारदलब्धया धिया अवापुः आनन्दपदं तदाविधः त्वम् ईश वादालयनाथ पाहि माम्। अनन्तरं श्लोकस्य अन्वयः प्रचेतसः दक्षं सुदं च अवाप्य कृताध्वराः नारदलब्धया धिया आनन्दपदम् अवापुः। हे ईश वादालयनाथ तादृशः त्वं मां पाहि। अन्ते श्लोकस्य सारांशश्च दशलक्षवर्षं भार्या साकं ससुखं वसतां प्रचेतसां दक्षः नाम पुत्रम् अलभत। ते भगवन्तम् आरराध च। नारदमहर्षिणा उपदिष्टात् अध्यात्मबोधात् ते परमानन्दपदं च प्रापुः। भो वादालयनाथ ईश तादृशः भवान् मम रोगानपि निवारयतु इति श्लोकस्य सारांशः। धन्यवादः।